श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीमद्भागवते तृतीयस्कन्धे तृतीयोऽध्यायः। उद्धव उवाच ततः स आगत्य पुरं स्वपित्रोः चिकीर्षया शम्बलदेवसंयुतः निपात्य तुङ्गाद्रिपुयूथनाथं हतं व्यकर्षत् व्यसुम् ओजसोर्व्याम्। उद्धव उवाच ततः स आगत्य पुरं स्वपित्रोः चिकीर्षया शम्बलदेवसंयुतः निपात्य तुङ्गात् रिपुयूथनाथं हतं व्यकर्षत् व्यसुम् ओजसोर्व्याम्। सान्दीपनिः सकृत् प्रोक्तं ब्रह्माधीत्य सविस्तरं तस्मै प्रादाद्वरं पुत्रं मृतं पञ्चजनोदरात् समाहुता भीष्मककन्यया ये श्रियः सवर्णेन बुभूषयैषां गान्धर्ववृत्त्या मिषतां स्वभागं जह्रे पदं मूर्ध्नि दधत् सुपर्णः। ककुत्मदो विद्धनसोदमित्वा स्वयंवरेणाग्निजितिम् उवाह तद्भग्नमानान् अपि गृध्यतोज्ञान् जघ्ने क्षतः शस्त्रभृदस्वशस्त्रैः। प्रियं प्रभुर्ग्राम्य इव प्रियाया विदित्सुरार्च्छत् द्युतरुं यदर्थे वज्र्याद्रवत्तं सगणोरुषान्तः क्रीडामृगो नूनमयं वधूनां सुतं मृधेक्षं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मथितं धरित्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तःपुरमाविवेश। तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जगृहुः प्रहर्ष म्रीडानुरागप्रहितावलोकैः। आसां मुहूर्त एकस्मिन् नानागारेषु योषितां सविधं जगृहे पाणिन् अनुरूपस्वमायया ता स्वपत्यान्यजनेत् आत्मतुल्यानि सर्वतः एकैकस्यां दश दश प्रकृतेर्विबुभूषया कालमागधशाल्वादीन् अनीकैरुन्धतः पुरम् अजीघनत् स्वयं दिव्यं स्वपुंसां तेज आदिशत् शम्बरं द्विविधं बाणं मुरं बल्वलम् एव च अन्यांश्च दन्तवक्त्रादीन् अवधीत्कांश्च घातयत्। अथ ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचालभुः कुरुक्षेत्रं येषाम् आपततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतः श्रियायुषं सुयोधनं सानुचरं शयानं भग्नोरुमुर्व्यां न ननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोणभीष्मार्जुन भीममूलैः अष्टादशाक्षौहिणिको मदंशैः आस्ते बलं दुर्विषहं यदूनां मिथो यदैषां भविता विवादो मध्वा मदाताम्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो मय्युद्यतेन्दर्धते स्वयं स्म। एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्मदर्शयन् उत्तरायां धृतः पूरोः वंशः साध्वभिमन्युना स वै द्रौण्यस्त्रसञ्छिन्नः पुनर्भगवता धृतः अयाजयद्धर्मसुतम् अश्वमेधैस्त्रिभिर्विभुः सोऽभीक्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः। भगवानपि विश्वात्मा लोकवेदपथानुगः कामान् सिषेवे द्वार्वत्याम् असक्तः साङ्ख्यमास्थितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मनाम् इमं लोकममुं चैव रमयन् सुतरां यदून् रेमे क्षणदया दत्तक्षणस्त्री क्षणसौहृदः तस्यैवं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत
दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विश्रम्भेत योगेन योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिः यदुभोजकुमारकैः कोपिता मुनयस्येपुः भगवन्मतकोविदाः ततः कतिपयैर्मासैः वृष्णिभोजान्धकादयः ययुप्रभासं संहृष्टा रथैर्देवविमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषींश्चैव तदम्भसा तर्पयित्वाथ विप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांसि अजिनकम्बलान् यानं रथानिभान् कन्या धरां वृत्तिकरीम् अपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्थासवः शूराः प्रणेमुर्भुवि मूर्धभिः अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्थासवः शूराः प्रणेमुर्भुवि मूर्धभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।